उपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सर्वमेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः तेषोऽधिकतरस्तेषाम् अव्यक्तासहितचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मनः आदस्व मयि बुद्धिं निवेशय मय्येव अनवोर्जनसंशयः अतचित्तं समादातुं न शक्नोमि मयि स्थिरम् अभ्यासयोगेन ततो शक्तुं धनञ्जय अभ्यासेन समर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अदैरलक्ष्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं तदनुकुर्यात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाज्ञानं विशिष्यते ज्ञानात् कर्मफलत्यागः त्यागाच्च अद्वेषः सर्वभूतानां मैत्रकरुण एव च निर्ममो निरहङ्कारः